Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Chaturdham Dasakam, Yoga and its attainment. Kalyatam mama kurushva tavatim kalyate bhavadu pasanam yaya spashtam अष्टविधयोग चर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् कल्यतां मम कुरुष्व तावतीं कल्यते भवतु पासनं यया स्पष्टम् अष्टविधयोग चर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टम् अष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दुडतादिभिर्यमैः आप्लवादि नियमैश्च पाविताः कुर्महे दुडममि सुखासनं पङ्कजाढ्यमपि वा भवत्पराः ब्रह्मचर्य दुडतादिभिर्यमैः आप्लवादि नियमैश्च पाविताः कुर्महे दुडममि सुखासनं पङ्कजाढ्यमपि वा भवत्पराः ब्रह्मचर्यदुडतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दुडममि सुखासनं पङ्कजाढ्यमपि वा भवत्पराः तारम् अन्तरनुचिन्त्य सन्ततं प्राणवायुम् अभियम्य निर्मलाः इन्द्रियाणि विषयात् अतापहृत्यास्महे भवतु पासनोन्मुखाः तारम् अन्तरनुचिन्त्य सन्ततं प्राणवायुम् अभियम्य निर्मलाः इन्द्रियाणि विषयात् अतापहृत्यास्महे भवतु पासनोन्मुखाः तारम् अन्तरनुचिन्त्य सन्ततं प्राणवायुम् अभियम्य निर्मलाः इन्द्रियाणि विषयात् अतापहृत्यास्महे भवतु पासनोन्मुखाः अस्फुटे वपुषि ते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रताम् उद्वहेम भवदङ्घ्रि चिन्तकाः
अस्फुटे वपुषि ते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रताम् उद्वहेम भवदङ्घ्रि चिन्तकाः। अस्फुटे वपुषि ते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटा वयव भेद सुन्दरं त्वद्वपुः सुचिर शील नावसात् आश्रमं मनसि चिन्तयामहे ध्यान योग निरताः त्वदाश्रयाः। विस्फुटा वयव भेद सुन्दरं त्वद्वपुः सुचिर शील नावसात् आश्रमं मनसि चिन्तयामहे ध्यान योग निरताः त्वदाश्रयाः। विस्फुटावयव भेदसुन्दरं त्वद्वपुः सुचिरशीलनावसात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरताः त्वदाश्रयाः। यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तुते। विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष श्रीकृष्ण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama
Rama Rama Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.